श्री स्वामी समर्थ. आपण ऐकत आहात श्री विठ्ठल रुक्मिणी स्तोत्र. तुलसीहारधरं सर्वाभूषणभूषितं कृष्णं कारुण्यभरितं पाण्डुरङ्गम् अहं भजे. शङ्खपद्मधरं दिव्यं मन्दस्मितमुखाम्बुजं पुण्डलीकेन वन्द्यं तं पाण्डुरङ्गमहं भजे. नारायणं महाबाहुं विश्वात्मानं परं तपं ललाटे लिङ्गधरणं पाण्डुरङ्गमहं भजे. भक्तानां पालकं पूर्णं परमानन्दं विग्रहं नादब्रह्ममयं सौम्यं पाण्डुरङ्गम् अहं भजे. रुक्मिणीं कृष्णभार्याञ्चं रङ्गनाथप्रियां शुभां देवीं विश्वात्मिकां कान्तां कमलां सततं भजे. क्षीरसागरकन्यां तां सर्वाभरणभूषितां मोक्षदात्रीं परां विद्यां कमलां सततं भजे. कर्णताटङ्गभूषां च मातरं पद्ममालिनीं स्वर्णपात्रधरां दिव्यां कमलां सततं भजे. महाराज्ञी महादेवीं महालक्ष्मीं शुभाशिणीं कमलाक्षीं सुशान्तां कमलां सततं भजे. इति श्री विठ्ठल रुक्मिणी स्तोत्रम. श्री विठ्ठल रुक्मिणी माता चरणार्पणमस्तु. शुभं भवतु.